वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम्। वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम्। वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम्। वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम्। वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम्। वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखी पराम्। वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम्। वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम्। वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम्। वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम्। वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम्। वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखी पराम्। वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम्। वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम्। वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम्। वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम्। वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम्। वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखी पराम्। वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम्। वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम्।
वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखी पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखी पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखी पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम्
वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं बीजोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं परां वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं बीजोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखी परां वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं परां वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं परां वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं परां वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं परां वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं परां वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखी परां वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं परां वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं परां वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं परां वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं परां वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं परां वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखी परां वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं परां वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं परां वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं परां वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं परां वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं परां वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां
स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखी पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून्विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून्विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून्विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून्विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून्विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून्विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखी पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून्विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून्विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून्विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून्विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून्विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून्विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखी पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून्विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून्विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून्विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून्विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून्विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून्विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखी पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून्विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम्
वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखी पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखी पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखी पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम् वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम्
वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं परां वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं परां वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखी परां वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं परां वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं परां वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं परां वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं परां वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं परां वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखी परां वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं परां वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं परां वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं परां वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं परां वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं परां वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखी परां वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं परां वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं परां वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं परां वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं परां वाग्दण्डिनीं स्तम्भयित्रीं च शत्रून् विवेकवाणीं विजयोत्कर्षदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं परां
वाग्दण्डिनीं स्तम्भयित्रीं च शत्रुनिविवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखी परां वाग्दण्डिनीं स्तम्भयित्रीं च शत्रुनिविवेकवाणीं विजयोत्कर्षिदां स्वार्थसिद्धिं जननीं दयालुं नमामि देवीं बगिलामुखीं पराम्।